श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसुनामसंवत्सरस्य उत्तरायणे शिशिरऋतौ फाल्गुणमासे शुक्लपक्षे अद्य द्वितीयातिथौ वासराद्वासरस्तु बृहस्पतिवासरे अधिदिवसनक्षत्रे पूर्वभाद्रपदानक्षत्रे महानक्षत्रे धनिष्ठानक्षत्रे कुम्भस्थिते श्रीसूर्ये कुम्भस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु ग्रहेषु यथा यथा स्थानानि तत्सु सिद्धिनामयोगे कौलवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेषु श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राद्धरते पापं योगाद्रोगनिवारणं करणात्कारसिद्धिञ्च पञ्चकफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत शुभं ब्रूयात्। लोकाः समस्ता सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।